గురుభ్యో నమః. శ్రీ వెంకటేశ్వర అష్టోత్తర శతనామ స్తోత్రము. ధ్యానం. శ్రీ వెంకటాచలాధీశం శ్రీ ఆధ్యాసితవక్షసం శ్రితచేతనమందారం శ్రీనివాసమహం భజే. మునయ ఊచుః సూత సర్వార్థతత్వజ్ఞ సర్వవేదాంతపారగ येन चाराधितः सद्यः श्रीमद्वेङ्कटनायकः भवत्यभीष्टसर्वार्थप्रदस्तद्ब्रूहि नो मुने इति पृष्टस्तथा सूतो ध्यात्वा स्वात्मनि तत्क्षणात् उवाच मुनिशार्दूलान् श्रूयतामिति वै मुनिः। श्रीसूत उवाच अस्ति किंचिन्महाद्गोप्यं भगवत्प्रीतिकारकं पुरा शेषेण कथितं कपिलाय महात्मने नाम्नामष्टशतं पुण्यं पवित्रं पापनाशनम् आदाय हेमपद्मानि स्वर्णदीसम्भवानि च। ब्रह्मा तु पूर्वमभ्यर्च्य श्रीमद्वेङ्कटनायकम् अष्टोत्तरशतैर्दिव्यैर्नामभिर्मुनिपूजितैः स्वाभीष्टं लब्धवान् ब्रह्मा सर्वलोकपितामहः भवद्भिरपि पद्मैश्च समर्च्यस्तैश्च नामभिः तेषां शेषनगाधीश मानसोल्लासकारिणां नाम्नामष्टशतं वक्ष्ये वेङ्कटाद्रिनिवासिनः। आयुरारोग्यदं पुंसां धनधान्यसुखप्रदं ज्ञानप्रदं विशेषेण महदैश्वर्यकारकम् अर्चयेन्नामभिर्दिव्यैः वेङ्कटेशपदाङ्कितैः नाम्नामष्टशतस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः। छन्दोऽनुष्टुप् तथा देवो वेङ्कटेश उदाहृतः नीलगोक्षीरसम्भूतो बीजमित्युच्यते बुधैः। श्रीनिवासस्तथा शक्तिर्हृदयं वेङ्कटाधिपः विनियोगस्तथाभीष्टसिद्ध्यर्थे च निगद्यते। स्तोत्रम्। ॐ नमो वेङ्कटेशाय शेषाद्रिनिलयाय च वृषदृग्गोचरायाथ विष्णवे सततं नमः। सदं जनगिरीशाय वृषाद्रिपतये नमः। मेरुपुत्रगिरीशाय सरहस्वामितटीजुषे कुमारकल्पसेव्याय वज्रदृग्विषयाय च सुवर्चलासुतन्यस्तसैनापत्यभराय च रामाय पद्मनाभाय सदा वायुस्तुताय च त्यक्तवैकुण्ठलोकाय गिरिकुञ्जविहारिणे हरिचन्दनगोत्रेन्द्रस्वामिने सततं नमः। शङ्खराजन्यनेत्राब्जविषयाय नमो नमः। वसूपरिचरत्राते कृष्णाय सततं नमः। अब्धिकन्यापरिष्वक्तवक्षसे वेङ्कटाय च सनकादिमहायोगिपूजिताय नमो नमः। देवजित्प्रमुखानन्तदैत्यसङ्घप्रणाशिने श्वेतद्वीपवसन्मुक्तपूजिताङ्घ्रियुगाय च शेषपर्वतरूपत्वप्रकाशनपराय च सानुस्थापिततार्क्ष्याय तार्क्ष्याचलनिवासिने मायागूढविमानाय गरुडस्कन्धवासिने अनन्तशिरसे नित्यमनन्ताक्षाय ते नमः। अनन्तचरणायाध श्रीशैलनिलयाय च दामोदराय ते नित्यं नीलमेघनिभाय च ब्रह्मादिदेवदुर्दर्शविश्वरूपाय ते नमः। वैकुण्ठागतसद्देमविमानान्तर्गताय च अगस्त्याभ्यर्थिता शेषजनदृग्गोचराय च वासुदेवाय हरये तीर्थपञ्चकवासिने। वामदेवप्रियायाध जनकेष्टप्रदाय च। मार्कण्डेय महातीर्थजातपुण्यप्रदाय च। वाक्पति ब्रह्मदात्रे च चन्द्रलावण्यदायिनि। नारायणनगेशाय ब्रह्मक्लुप्तोत्सवाय च। शङ्खचक्रवरा नम्रलसत्करतलाय च। द्रवन्मृगमदासक्तविग्रहाय नमो नमः। केशवाय नमो नित्यं नित्ययौवनमूर्तये। अर्धितार्थप्रदात्रे च विश्वतीर्थाघहारिणे। तीर्थस्वाమి सरस्नातजनाभीष्टप्रदायिने। कुमारधारिका वासस्कन्दाभीष्टप्रदाय च। जानुदघ्नसमद्भूतपोत्रिणे कूर्ममूर्तये। किन्नरद्वन्द्वशपान्तप्रदात्रे विभवे नमः। वैखानसमुनिश्रेष्ठपूजिताय नमो नमः। सिंहाचलनिवासाय श्रीमन्नारायणाय च। सद्भक्तनीलकण्ठार्च्य नृसिंहाय नमो नमः। कुमुदाक्षगणश्रेष्ठ सैनापत्यप्रदाय च। दुर्मेधः प्राणहर्त्रे च श्रीधराय नमो नमः। क्षत्रियान्तकरामाय मत्स्यरूपाय ते नमः। पाण्डवारिप्रहर्त्रे च श्रीकराय नमो नमः। उपत्यकाप्रदेशस्थशङ्करध्यातमूर्तये। रुक्माब्जसरसीकूललक्ष्मीकृततपस्विने। लसल्लक्ष्मीकराम्भोजदत्तकल्हारकस्रजे। शालग्रामनिवासाय सुखदृग्गोचराय च। नारायणार्थिताशेषजनदृग्विषयाय च। मृगया रसिकायाध वृषभासुरहारिणे। अञ्जनागोत्रपतये वृषभाचलवासिने। अञ्जनासुतदात्रे च माधवीयाघहारिणे। प्रियङ्गुप्रियभक्षाय श्वेतकोलवराय च। नीलधेनुपयोधारा शकदेहोद्भवाय च। शङ्करप्रियमित्राय चोळपुत्रप्रियाय च। सुधर्मिणी सुचैतन्यप्रदात्रे मधुघातिने। कृष्णाख्यविप्रवेदान्तदेशिकत्वप्रदाय च। वराहाचलनाथाय बलभद्राय ते नमः। त्रिविक्रमाय महते हृषीकेशाय ते नमः। अच्युताय नमो नित्यं नीलाद्रिनिलयाय च। नमः क्षीराब्धिनाथाय वैकुण्ठाचलवासिने। मुकुन्दाय नमो नित्यमनन्ताय नमो नमः। विरिञ्चाभ्यर्थितानीतसौम्यरूपाय ते नमः। सुवर्णमुखरी स्नातमनुजाभीष्टप्रदायिने। हलायुधजगत्तीर्थसमस्तफलदायिने। गोविन्दाय नमो नित्यं श्रीनिवासाय ते नमः। अष्टोत्तरशतं नाम्नां चतुर्ध्या नमसान्वितं। यः पठेत् शृणुयान् नित्यं श्रद्धाभक्तिसमन्वितः। तस्य श्रीवेङ्कटेशस्तु प्रसन्नो भवति ध्रुवम्। अर्चनायां विशेषेण ग्राह्यमष्टोत्तरं शतम्। वेङ्कटेशाभिधेयैर्यो वेङ्कटाद्रिनिवासिनम्। अर्चयेन्नामभिस्तस्य फलं मुक्तिर्न संशयः। गोपनीयमिदं स्तोत्रं सर्वेषां न प्रकाशयेत्। श्रद्धाभक्तियुजामेव दापयेन्नाम सङ्ग्रहम्। इति शेषेण कथितं कपिलाय महात्मने। कपिलाख्यमहायोगिसकाशास्तु मया श्रुतम्। तदुक्तं भवता मध्य सद्यः प्रीतिकरं हरेः। इति श्रीवराहपुराणे श्रीवेङ्कटाचलमाहात्म्ये श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रं सम्पूर्णं शुभम्।